शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः सप्तदश अध्यायं पठामः। सप्तदशाध्याये चत्वारः श्लोकाः पठिताः अस्माभिः। चतुर्थश्लोकः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः इत्ययं श्लोकः अस्माभिः पूर्वकक्षायां पठितः। अत्र विषयः कः? अस्माकं गुण अस्माकं श्रद्धा यादृशी श्रद्धा भवति तस्याः श्रद्धायाः अनुसारेण एव वयं देवान् अस्माकं देवान् अपि देवानां चयनम् इत्युक्ते सेलेक्शन्। देवानां चयनं कुर्मः, देवान् चिनुमः अथवा एवम् यदि मम सात्विकी श्रद्धा वर्तते चेत् सात्विकान् देवान् एव अहं चिनोमि। अथवा मम तामसी श्रद्धा वर्तते चेत् तत्सदृशान् जनान् एव तत्सदृशान् देवान् इति न, भूतगणान् वा प्रेतान् वा पिशाचान् वा अहं चिनोमि। एवं भवति अस्माकं मनुष्याणां स्वभावः एवं भवति इति। मनुष्याणां स्वभावानुसारेण एव तेषाम् आहारः भवति, तेषां मित्राणि भवन्ति, सर्वे व्यवहाराः अपि। सर्वेषु व्यवहारेषु तेषां स्वभावानुसारेण एव भवन्ति। एवं समानशीलाः इति ह्यस्तनकक्षायां मया उक्तं खलु, समानशीलैः सह एव मैत्री भवति, समानशीलैः सह एव सर्वे व्यवहाराः भवन्ति। एवम् अस्माकं स्वभावः, मनुष्याणां स्वभावः एवमस्ति। इदानीं पञ्चमश्लोकः अस्माभिः पठनीयः। पञ्चमश्लोकः श्रीनिवासः पठतु। श्रीनिवास। अथेवाचः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। अशास्त्रविहितं समासः। अशास्त्रविहितं घोरं तप्यन्ते ये तपः जनाः दम्भाहंकार संयुक्ताः इति एक एव शब्दः समासः। कामरागबलान्विताः इति पुनः एक एव समासः। अत्र अर्थः कः? अशास्त्रविहितम् अर्थात् शास्त्रे न विहितम् अथवा शास्त्रविरुद्धमिति। शास्त्रे विहितं शास्त्रविहितमिति। शास्त्रे यद् विहितं तत् शास्त्रविहितम् अथवा शास्त्रेषु विहितम् अथवा शास्त्रेण विहितं किमपि वा वक्तुं शक्नुमः। शास्त्रेण विहितं शास्त्रविहितं, शास्त्रे विहितं शास्त्रविहितम् इति वा वक्तुं शक्नुमः। न शास्त्रविहितम् अशास्त्रविहितमिति नञ् समासः। शास्त्रे विहितमिति प्रथमः, अनन्तरं च न शास्त्रविहितम् अशास्त्रविहितमिति। अर्थात् शास्त्रे न उक्तं। विहितम् इत्युक्ते विधि। विधिः इत्युक्ते धा धा धातुः खलु। धा इत्युक्ते धा टु धाय् धारणपोषणयोः इति। धा धातोः किं भवति? हितम् इति भवति। पुरोधाः पुरोहितः इति भवति। धा शब्दः हितः, पुरोहितः, अग्रे स्थापितः इति। विहितम् इत्यपि। विहितम् इत्युक्ते श्रुतौ एवं करणीयम् एवं करणीयम् एवं करणीयम् इति शास्त्रे उक्तं। यत् उक्तम् अथवा न करणीयं न करणीयं न करणीयम् इति अपि विधि निषेध द्वावपि द्वावपि शास्त्रविहितम् इति वदामः। स्थूलरूपेण शास्त्रविहितम्, एतत् शास्त्रविहितमस्ति, एतत् शास्त्रविहितं नास्ति इत्येवं वदामः। एवम् अशास्त्रविहितम् अर्थात् अत्र अस्मिन् अध्याये केषां प्रसक्तिः? ये जनाः शास्त्रं सम्यक् न जानन्ति अथवा उपेक्षन्ते, शास्त्रम् उपेक्षन्ते। केचन जनाः शास्त्रं न जानन्ति अपि। तादृशाः जनाः अत्र विवक्षिताः खलु। एवम् अशास्त्रविहितं कुर्वन्ति एते जनाः। अत्र सात्विकानां प्रसक्तिः नास्ति अत्र अस्मिन् श्लोके अनन्तरश्लोके अपि। अत्र पञ्चमश्लोकः षष्ठश्लोकः एवं श्लोकद्वयमपि एकं वाक्यम्। अस्मिन् श्लोके वाक्यं समाप्तं नास्ति। षष्ठश्लोकेन सार्धं वाक्यस्य समाप्तिः भवति। एवम् अशास्त्रविहितं घोरं
घोरशब्दस्य अर्थः कः? घोरशब्दस्य पीडाकरम् इति शङ्कराचार्याः लिखन्ति। पीडाकरम् पीडाकरम् इत्युक्ते शरीरस्य पीडा भवति, शरीरस्य अत्यन्तं प्राणिनां पीडा भवति, आत्मनस्य पीडा भवति। शङ्कराचार्याणां भाष्यं पश्यामः। अशास्त्रविहितं न शास्त्रविहितं घोरं पीडाकरं प्राणिनां। पीडाकरम् अर्थात् उदाहरणतया वयं शृणुमः कुत्र तपः कुर्वन्ति राक्षसाः, तपः कुर्वन्ति। केचित् जनाः स्वमांसमपि कर्तयित्वा छुरेण वा अथवा असि इत्युक्ते खड्गेन वा स्वमांसमपि स्वीकृत्य तत्र अग्नौ होमं कुर्वन्ति। अथवा रावणः एकवारं स्वशीर्षाणि एव कर्तयित्वा होमे स्थापितवान् इति। अन्तिमः शीर्षः यदा कर्तयितुं प्रयत्नम् अकरोत् तदानीं अथवा देवः वा कश्चित् देवः वा देवी वा प्रत्यक्षः तत्र तस्य पुरतः आविर्भूत्वा वरं दत्तवान् वा दत्तवती वा। काचित् कथा वर्तते, एवं वर्तते। अहं चिन्तयामि ईश्वरस्य उपासना समये एव ईश्वरस्य किम् ईश्वरात् वरान् प्राप्तुं सः एवं कृतवान् इति काचित् कथा वर्तते। रामायणे नास्ति इति मन्ये, परन्तु अन्यत्र पुराणेषु रामायणे अस्ति नास्ति इति मन्ये, कुत्रचित् अन्यपुराणेषु वर्तते। एवं स्वमांस अत्र नीलकण्ठमहाशयः लिखन्ति स्वमांसहोमेन इत्यपि लिखन्ति नीलकण्ठव्याख्यायां। अशास्त्रविहितं शास्त्रं वेदादि तद्विरोधिना कौलिकादि आगमेन इति ते लिखन्ति। के? नीलकण्ठचतुर्धरः कौलिकादि आगमेन। कौलिक इत्युक्ते कुल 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 किं कुलार्णवतन्त्रमिति कश्चित् तन्त्रग्रन्थः वर्तते, किमपि तन्त्रग्रन्थः वर्तते। तत्र वामाचारमार्गः निर्दिष्टः। वामाचारः इत्युक्ते मांसस्य होमं, मांसेन होमं मांसमेव आहुतिरूपेण दीयते। एवमेव किं तत्र श्मशानेषु स्थित्वा तत्र ते पूजां कुर्वन्ति। अथवा शवानाम् उपरि उपविश्य तत्र पूजां कुर्वन्ति। एतादृशाः प्राक्टिसस् इति वदामः खलु, एतादृशी वृत्तिः किं कुलाचारः इत्युक्ते अस्माकं कुले आगतः आचारः इति न। कुलार्णवतन्त्रे अथवा वामाचारः दक्षिणाचारः इति आचारद्वयं वर्तते खलु। एवं कौलिकाद्यागमेन विहितं घोरम्। घोरम् इत्युक्ते स्वमांसहोमेन अथवा ब्राह्मणलोहितादिना। ब्राह्मणलोहितादिना इत्युक्ते ब्राह्मणस्य रक्तम् इत्युक्ते कश्चित् ब्राह्मणः तत्र वध्यः भवति। ब्राह्मणः यदि वध्यते चेत् तत्र आहुतिरूपेण दीयते चेत् देवी वा देवः वा झटिति प्रसन्नो भवति इति तेषां किं विश्वासः। अत्र वयं शङ्करविजयम् इति ग्रन्थः वर्तते खलु, विद्यारण्यस्वामिना रचितः ग्रन्थः शङ्करविजयमिति। तत्र शङ्करग्रन्थे अपि कश्चित् कापालिकः आगत्य शङ्कराचार्याणां पुरतः आगत्य भवान् सन्यासी खलु, देहेन्द्रियसङ्घातेन सह तव किमपि प्रेम नास्ति, तव देहं मह्यं देहि, अहं तत्र आहुतिं दत्वा अहं कांश्चित् वरान् प्राप्स्यामि इति। तत्र शङ्कराचार्य अङ्गीकरोति, परन्तु तस्य शिष्याः, शङ्कराचार्याणां शिष्याः तद् दृष्ट्वा अहं सम्यक् न स्मरामि, परन्तु तत्र तत्र यदा शङ्कराचार्यान् तत्र आहुतिं अथवा हन्तुं सः खड्गं उन्नयति, तदानीं किं भवति? तदानीं कश्चित् शिष्यः अथवा शिष्यस्य उपरि आवेशः भवति। कस्य आवेशः? नृसिंहस्य आवेशः भवति इति वा किमपि भवति। अनन्तरं सः कापालिकः एव हतो भवति इति काचित् कथा वर्तते। कापालिकस्य विश्वासः एवम् आसीत्, यदि शङ्कराचार्यः उत्तमब्राह्मणः खलु, यदि तं हत्वा अहं देवीं तर्पयामि चेत्
अहं किं शक्तिं साधयामि इति पवर्स् इति वदामः खलु सिद्धयः सिद्धयः भविष्यन्ति इति तस्य विश्वासः आसीत्। एवं ब्राह्मणलोहितादिना ब्राह्मणानां हननमपि उत्तमं कर्म इति कैश्चित् निर्णीतमासीत् तस्मिन् समये। ब्राह्मणलोहितादिना देवतासन्तर्पणाद्यात्मकं ये जनाः देवतासन्तर्पणार्थं देवतान् तर्पयितुम् ते एवं कर्तुम् इच्छन्ति तान् असुरनिश्चयान् इति विद्धि इति द्वयोः सम्बन्धः। असुरनिश्चयान् इति अग्रिमश्लोके एव आगच्छति। एवं घोरः तपः इत्युक्ते अयमेव घोरः इदमेव घोरं तपं तु घोरं तपः इति नपुंसकलिङ्गशब्दः खलु। घोरं तपः अशास्त्रविहितं घोरं तप्यन्ते ये तपः तप्यन्ते इत्युक्ते तपः आचरन्ति ये जनाः ये तपः ये तपः ये तपः जनाः तपः इत्युक्ते अत्र यज्ञादयः अपि स्वीकरणीयाः इति न केवलं तपः अपि तु यज्ञविषये अपि एवं कुर्वन्ति दानविषये अपि एवं कुर्वन्ति इति इत्येवं स्वीकरणीयम्। अत्र अस्मिन् श्लोके राजसानां प्रवृत्तिः अस्मिन् श्लोके पञ्चमश्लोके राजसानां जनानां प्रवृत्तिः अस्मिन् श्लोके तामसानां प्रवृत्तिः अग्रिमश्लोके षष्ठश्लोके तामसानां प्रवृत्तिः तत्र वर्णितमस्ति। अत्र राजसाः किं कुर्वन्ति इत्युक्ते अशास्त्रविहितं घोरं तपः कुर्वन्ति। केचित् जनाः पञ्चाग्निषु मध्ये सर्वत्र अग्निं स्थापयित्वा उपरि चण्डः मार्ताण्डः वर्तते एवं पञ्चाग्निमध्ये इति वदामः। केचित् जनाः शिलानाम् उपरि स्थित्वा तप्तशिलानाम् उपरि स्थित्वा तत्र पूजां कुर्वन्ति। एवं कुर्वन्ति अथवा एकेन पादेन स्थित्वा अथवा अङ्गुलि अङ्गुल्याः अङ्गुलीनाम् उपरि स्थित्वा तपः कुर्वन्ति इति इत्येवं वयं कथासु पठामः। एवमेव स एव तदेव घोरं तपः इति। तप्यन्ते ये तपः जनाः दम्भाहङ्कारसंयुक्ताः दम्भश्च अहङ्कारश्च दम्भश्च दम्भ अहङ्कारौ इति दम्भः अहङ्कारः इति द्वौ अपि पुंलिङ्गशब्दौ खलु। दम्भश्च अहङ्कारश्च दम्भ अहङ्कारौ ताभ्यां संयुक्ताः इति दम्भ अहङ्कारसंयुक्ताः दम्भेन अहङ्कारेण च संयुक्ताः अर्थात् ये यत् कर्म ते कुर्वन्ति दम्भपूर्वकं कुर्वन्ति। दम्भः इति शब्दस्य अर्थं वयं जानीमः पूर्वमपि पठितमस्ति। किं दम्भः इत्युक्ते धर्मध्वजित्वम् इति शङ्कराचार्यैः लिखितमासीत् खलु। धर्मध्वजित्वम् अहमेव धार्मिकः इति ध्वजं स्वीकृत्य अहं सर्वान् उद्दिश्य वदामि सर्वान् दृष्ट्वा अहमेव धार्मिकः इति अहं वदामि तदेव धर्मध्वजित्वम् इति। होल्डिंग ए फ्लैग and announcing to everyone धर्मध्वजित्वम् इति। एते जनाः किं कुर्वन्ति ओ सर्वे जनाः पश्यन्तु 10,000 लीटर् मितं घृतम् अत्र हुतं भवति सर्वे आगच्छन्तु इति कदाचित् आह्वानानि प्रेषयन्ति जनाः। अहमपि दृष्टवान् तादृशानि आह्वानपत्राणि। तत्र किं वर्तते सहस्र किं दशसहस्र न केवलम् 1,000 10,000 लीटर् मितं घृतं तत्र आहुतं भवति भवन्तः सर्वे आगच्छन्तु पश्यन्तु इति। तदेव स एव दम्भः इति अहङ्कारः। एवमेव अहं पूज्यः अहम् उत्कृष्टः अहम् उत्तमवंशे जातः अहम् एवं विद्वान् अहम् एवं पण्डितः शास्त्रज्ञः इत्येवं वा धनी इति वा बलाढ्यः इति वा बहूनि बहूनि कारणानि भवन्ति खलु। अहङ्कारस्य बहूनि कारणानि भवन्ति। एवं दम्भेन अहङ्कारेण च युक्ताः। एवं कामरागबलान्विताः कामश्च रागश्च कामरागौ कामश्च रागश्च कामरागौ तत्कृतं बलं कामरागाभ्यां कामरागाभ्यां कृतं बलं कामेन रागेण कामस्य बलं रागस्य बलं द्वयोरपि। तत्र कामः इत्युक्ते इच्छा रागः इत्युक्ते अत्यन्तम् अत्यन्तम् इच्छा इत्येव। कामः इत्युक्ते तूष्णीम् अहमिच्छामि इति। रागः इत्युक्ते तस्मिन् अनुरक्तिः इत्यपि। तत्र कश्चित् किं भेदः वर्तते पश्यामः व्याख्यायां। तत्र
रागनिमित्तं तत्र मधुसूदनाचार्याणां व्याख्यायां कामः काम्यमानविषये कामः सम्यक् उक्तः सम्यक् अनायासेन कामः कामः विषयेषु अभिलाषः इति कामस्य विषये अभिलाषः रागः सदा तदभिनिविष्टत्वरूपो अभिष्वङ्गः सदा तत् मम समीपे एव भवतु सदा तत् ममैव भवतु इति अत्यन्तम् अनुरागः तस्मिन् एवं कामस्य रागस्य बलः इत्युक्ते किं तत् किं वक्तुं शक्यते इच्छा तीव्रता आग्रहः इत्युक्ते एङ्गर् इति न आग्रहः इत्युक्ते किम् अब्स्टिनेट् इन् एन् अब्स्टिनेट् मैनर् ऐ वाण्ट् इट् इति अब्स्टिनेट् मैनर् बलम् इत्युक्ते बै फोर्स् ओ तत्र मूकं करणीयमासीत् मूकं करिष्यामि क्षम्यताम् दम्भ अहंकार संयुक्ताः कामरागबलान्विताः कामः इंद्रिय विषयेषु सर्वेषु इंद्रिय विषयेषु ऐ मीन् अभिलाषः एवमेव अन्यः व्याख्याकारः लिखति ऐहिक आमुष्मिक भोगानां विषये इति लिखति सर्वे भोगाः अपि ऐहिकाः भवन्ति आमुष्मिकाः अपि भवन्ति खलु विषयाः सर्वेपि केचित् ऐहिकाः विषयाः केचित् आमुष्मिकाः विषयाः आमुष्मिकाः इत्युक्ते परलोकविषयाः इति बलम् इत्युक्ते इच्छा तीव्रता कामराग बलान्विताः तैः अन्विताः सन्तः किं कुर्वन्ति अनन्तरश्लोकेन मिलित्वा तत्र वाक्यं समाप्तं भविष्यति इति अस्मिन् श्लोके वाक्यार्धमेव तत्र अस्माभिः दृष्टम् अनन्तरश्लोकेन सह वाक्यं समाप्तं भविष्यति अनन्तरश्लोकं पठतु श्रीनिवास कर्षयन्तः शरीरस्थम् वाचतु कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् उत्तमम् अत्र कर्षयन्तः इत्यपि वर्तते कर्षयन्तः श इत्युक्ते शारदा इति शब्दे श इति वर्तते खलु कर्षयन्तः इत्यपि कर्षयन्तः द्वौ अपि साधु एव शब्दौ अर्थः एक एव कर्षयन्तः इत्युक्ते पुल्लिङ्ग् इति कर्षयन्तः इति साधु इति मन्ये कर्षयन्तः इत्येव साधुतरम् इति मन्ये कस्मात् कारणात् इत्युक्ते कर्षयन्तः इत्युक्ते कृषि कुर्वन्तः इति कर्षयन्तः इति शब्दस्य कृषि कुर्वन्तः टु एमेशियेट् टु मेक् इट् वीक् इति कर्षयन्तः इत्युक्ते कृषि कुर्वन्तः कर्षयन्तः इत्युक्ते केवलं पुल्लिङ्ग् इति कर्षयन्तः इति आर् स्ट्रैनिङ्ग् इत्येवं कर्षयन्तः इति वरमिति मन्ये मम पुस्तके कर्षयन्तः इति वर्तते इत्युक्ते शारदा इति वत् शङ्कराचार्याणां भाष्ये अपि कर्षयन्तः इत्येव स्वीकृतमिति मन्ये कर्षयन्तः इत्येव शङ्कराचार्याणां भाष्ये स्वीकृतं कर्षयन्तः कृषि कुर्वन्तः कृशः इत्युक्ते वीकनिङ्ग् कृषि कुर्वन्तः इति कथम् उपासनादिन अनेकानि उपवासादीन उपवासान् करोति मनुष्यः 10 दिनपर्यन्तम् उपवासः इति वा मासपर्यन्तम् उपवासः इति वा उपवासान् कुर्वन्ति एवं कर्षयन्तः कर्षयन्तः शरीरस्थम् इति एक एव शब्दः शरीरे स्थितं शरीरे स्थितः शरीरस्थः शरीरस्थम् इति द्वितीय एकवचनं भूतग्रामम् अचेतसः एते जनाः सर्वेपि अचेतसः न चेताः यस्य न चेतः यस्य सः अचेताः इति न चेतः इत्युक्ते बुद्धिः इति अत्र अस्मिन् सन्दर्भे बुद्धिः इति न चेतः यस्य सः अचेताः इति अचेतसः इति बहुवचनशब्दः अचेताः इति शब्दस्य बहुवचनशब्दः अचेतसः इति अचेतसः इत्युक्ते बुद्धिहीनाः इति बुद्धिहीनाः विवेकशून्याः इति विवेकशून्याः किं कुर्वन्ति शरीरस्थं भूतग्रामं कर्षयन्तः किमपि कुर्वन्ति इति अग्रे वाक्यं वर्तते अचेतसः बुद्धिहीनाः ते भूतग्रामम् इत्युक्ते
भूतानां समुदायं भूतानाम् इत्युक्ते पञ्चभूतानां समुदायं पञ्चभूतानां समुदायः इत्युक्ते कः किं पञ्चभूतानां समुदायः इत्युक्ते अस्माकं शरीरेन्द्रियसङ्घातः एव शरीरेन्द्रियसङ्घातः एव पञ्चभूतानां समुदायः खलु एवं भूतग्रामं पञ्चभूतानां समाहार पञ्चानां भूतानां समाहारः पृथिव्यादिभूतसमुदायम् इति के शङ्कराचार्याणां वाक्य वा कर्षयन्तः भूतग्रामं करणसमुदायम् इति शङ्कराचार्याः लिखन्ति करणसमुदायं करणम् इत्युक्ते इन्द्रियाणि इन्द्रियाणां समुदायम् एवम् अचेतसः अविवेकिनः मां चैव अन्तःशरीरस्थं कर्षयन्तः शरीरस्थं भूतग्रामम् अर्थात् शरीरे यत् भूतग्रामं वर्तते तत् भूतग्रामं कर्षयन्तः पीडयन्तः न केवलं भूतग्रामं पीडयन्ति अपि तु मामपि पीडयन्ति इति वदति श्रीकृष्णः न केवलं भूतग्रामम् अन्यत् शुद्धचैतन्य स्वरूपं ब्रह्म तत्त्वम् अन्यत् खलु शुद्धचैतन्यस्वरूपं ब्रह्मतत्त्वं जीवरूपेण वर्तते खलु जीवरूपेण एव प्रविष्टं जीवरूपेण एव चैतन्यस्य प्रवेशः वर्तते इति खलु एवं मां चैव न केवलं एते जनाः एते मूर्खाः जनाः न केवलं शरीरस्थं भूतग्रामं पीडयन्ति अपि तु माम् अपि पीडयन्ति अहं कुत्र अस्मि अहमपि शरीरस्थः एव अस्मि मां चैव अन्तःशरीरस्थम् इत्युक्ते अन्तःकरणे अन्तःकरणप्रतिबिम्बितं चैतन्यम् इति वदामः खलु अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति वदामः खलु जीवः अपि ब्रह्मणः अंशः इत्येव श्रीकृष्णेन उक्तं खलु जीव ममैवांशो जीवलोके जीवभूतः सनातनः इति ममैव अंशः जीवलोके जीवभूतः सनातनः इति पूर्वम् अस्माभिः अयं श्लोकः पठितः आसीत् एवं मां चैव अन्तःशरीरस्थम् एते मूर्खाः माम् अपि पीडयन्ति मां कथं पीडयन्ति चैतन्यस्य कथं पीडा भवति इत्युक्ते एते जनाः उपवासादीन् कृत्वा अथवा अत्यन्तं दारुणं तपः आचरित्वा किं कुर्वन्ति मम आज्ञायाः उल्लङ्घनं कुर्वन्ति इति कथं कथं मां कर्षयन्ति इत्युक्ते मम आज्ञायाः उल्लङ्घनं कुर्वन्ति मम आज्ञालङ्घनेन इति शङ्कराचार्याणां वाक्यम् एवमस्ति इति मन्ये शंकराचार्य किं लिखन्ति मां चैव तत् कर्म बुद्धि साक्षीभूतं माम् इत्युक्ते साक्षिरूपेण एव वर्तते खलु साक्षी इति वयं वदामः जीवः जीवसाक्षी इति वदामः साक्षी चैतन्यम् इत्यपि वदामः साक्षीभूतम् अन्तःशरीरस्थं नारायणं कर्षयन्तः पीडयन्तः कथं मद अनुशासन अकरणमेव मत्कर्षणं शंकराचार्याः लिखन्ति मम अनुशासनस्य अकरणम् अहम् एवं न उक्तवान् एवं करणीयं घोरं तपः करणीयम् इति अहं न उक्तवान् घोरं तपः न करणीयम् इत्येव अहम् उक्तवान् परन्तु मम वचनं एते जनाः मूर्खाः न शृण्वन्ति मद अनुशासन अकरणमेव मत्कर्षणम् इत्युक्ते मम कर्षणं मम मां कर्षयन्ति कथं कर्षयन्ति इत्युक्ते मम आज्ञाम् उल्लङ्घयन्ति दे डिसोबे मै आर्डर्स् एवम् अनन्तर अन्य व्याख्याकारः लिखति उपवासानां बाहुल्येन किं भवति आत्मविचारस्य स्फुरणमपि न भवति शङ्करानन्दव्याख्यायाम् एवमस्ति यदि अत्यन्तं पीडाकरं तपः वयम् आचरामः चेत् किं भवति अत्यन्तं पीडाकरं तपः आचरामः यदि अन्नं न भवति चेत् तत्र किं भवति अन्नमयं हि सोम यमनः इत्युक्तं खलु अन्नमयं हि सोम यमनः यदि 10 दिनपर्यन्तं वा 15 दिनपर्यन्तं वा अन्नं न खादामः चेत् किमपि अन्नं न स्वीकुर्मः चेत् तदानीं किं भवति तदानीं तत्र बुद्धौ स्फुरणं मन्त्राः तत्र छान्दोग्योपनिषदि काचित् कथा वर्तते खलु अन्नमयं हि सोम यमनः इति वाक्यं तत्रैव तथैव तत्रैव दृश्यते तत्र पञ्चदशदिनपर्यन्तं शिष्यः उपवासं करोति अनन्तरं च गुरुः पृच्छति तत् यत् अधीतं वेदमन्त्राः अधीताः तान् वदतु इति सः तस्य स्फुरणं न भवति वेदमन्त्राणां स्फुरणं न भवति यत् चिन्तनीयं भवति तत् चिन्तनार्थं स्फुरणं न भवति स्फुरणम् इत्युक्ते मेमरी
यदि स्फुरणमेव न भवति चेत् आत्मविचारं कथं कर्तुं शक्नोति? तथापि तद्दृष्ट्यापि माम् एते जनाः पीडयन्ति इति। द्विधा पीडयन्ति, देर् आर् टु वेस् आफ् पीडयन्ति। कथं? प्रथमं मम आज्ञायाः उल्लङ्घनेन पीडयन्ति। भूतग्रामं पीडयन्ति। मां मां कथं पीडयन्ति इत्युक्ते मम आज्ञायाः उल्लङ्घनेन इति एकं रूपम्। अन्यत् रूपं, ते एवं पीडा आत्मनः पीडाकरणेन किं भवति? स्फुरणमपि न भवति, बुद्धिः अपि नश्यति, बुद्धिः अपि न भवति। ते कथं आत्मविचारस्य यदि आत्मविचारस्य स्फुरणमेव न भवति चेत् कथं मां ज्ञास्यन्ति? एवम् एवं रूपेणापि मां कर्षयन्ति, मां पीडयन्ति, पुरुषार्थं न साधयन्ति इति। मोक्षः इति उत्तमः अत्युत्तमः पुरुषार्थः खलु, पुरुषार्थं ते न साधयन्ति इति। अनन्तरं व्याख्यायां किं वर्तते इति पश्यामि। अन्तःशरीरस्थं कर्षयन्ति तान् विद्धि आसुरनिश्चयान्। एते जनाः आसुरनिश्चयाः। आसुरनिश्चयाः इत्युक्ते आसुरः निश्चयः। निश्चयः इत्युक्ते डिटर्मिनेशन् इति वा, निश्चयः इत्युक्ते तेर् डिसिशन् इति वा। एवं तपः करणीयः इति डिसिशन् स्वीकृतं तैः। एवं घोरं तपः करणीयम् इति तैः डिसिशन् अथवा निश्चयः स्वीकृतः। एवम् आसुरनिश्चयः। अयं निश्चयः कीदृशः इत्युक्ते न तु सात्विकी निश्चयः, न तु राजसी सात्विकी निश्चयः, अपि तु राजसी अथवा तामसः निश्चयः अथवा राजसः निश्चयः। अत एव आसुरः, आसुरनिश्चयः इति। आसुरः निश्चयः येषां ते आसुरनिश्चयाः इति। तान् इति द्वितीय बहुवचनम्। आसुरनिश्चयान् तान् विद्धि। तादृशाः जनाः आसुरनिश्चयाः, अर्थात् तेषां यः निश्चयः अस्ति सः निश्चयः आसुरः निश्चयः। दे हैव टेकन सच सम डेमोनिक डिसिशन इति। डेमोनिक डिसिशन आसुर निश्चयः इत्युक्ते सम डेमोनिक डिसिशन इति। एवं तान् विद्धि आसुर निश्चयान्। वेदार्थ विरोध रूपः निश्चयः। यदि वयम् अन्य व्याख्यां पश्यामः चेत् किं पश्यन्ति, किं पश्यामः? शरीरान्तस्थितं कर्षयन्तः सर्वपुरुषार्थभ्रष्टान् इति मधुसूदन सरस्वती लिखति। सर्वपुरुषार्थभ्रष्टान्। एते जनाः पुरुषार्थं न प्राप्नुवन्ति इति। सर्वपुरुषार्थेभ्यः भ्रष्टाः इति। वेदार्थविरोधी निश्चयः येषां। तेषां निश्चयः कीदृशः इत्युक्ते वेदार्थविरोधी। वेदस्य अर्थः यः भवति तस्य विरोधी निश्चयः ते स्वीकुर्वन्ति इति। एवं असुरत्वजातिरहितानां च मनुष्याणां कर्मणैव। एवं पञ्चमश्लोके राजसानां प्रवृत्तिः दर्शितः, अर्थात् अशास्त्रविहितं घोरं तप्यन्ते इति पञ्चमश्लोके राजसानां प्रवृत्तिः दर्शिताः। षष्ठश्लोके तामसानां प्रवृत्तिः। ततोपि मूढाः अथवा मूर्खाः कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैव अन्तःशरीरस्थम्। अथवा उभयत्रापि पञ्चमश्लोके षष्ठश्लोके उभयत्रापि राजस तामसानां प्रवृत्तिः इत्यपि वक्तुं शक्नुमः। पञ्चमश्लोके एवमस्ति, नाम षष्ठश्लोके एवमस्ति इति नीलकण्ठव्याख्यायां वर्तते। परन्तु द्वयोः अपि एक एव अर्थः इति स्वीकर्तुं शक्नुमः। अर्थात् तामसानां राजसानां प्रवृत्तिः पञ्चमश्लोके तथा षष्ठश्लोके वर्णितमस्ति इति वक्तुं शक्नुमः। अनन्तरं सप्तमश्लोकं पठतु श्रीनिवास। आहारस्त्वपि सर्वस्य। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। ओके, तत्र इतः आरभ्य आहारः कीदृशः भवति, यज्ञः, दानं, तपः इत्यादीनां विषये 15 श्लोकाः अत्र अग्रे वक्ष्यमाणाः अग्रे भवन्ति। तेषां श्लोकानां अवतारिकारूपेण अयं श्लोकः। अग्रे श्रीकृष्णः 15 श्लोकान् वक्ष्यति। तेषां श्लोकानाम् अवतारिकारूपेण अयं श्लोकः। आहारः त्रिविधः वर्तते, यज्ञः त्रिविधः वर्तते, तपः त्रिविधः वर्तते, तथा दानमपि त्रिविधः वर्तते इत्येवं श्रीकृष्णः अस्मिन् श्लोके वदति।
आहारः तु अपि आहारस्त्वपि इत्यत्र आहारः तु अपि सर्वस्य सर्वस्य इत्युक्ते सर्वेषां जनानाम् इति सर्वेषां जनानां सह सर्वेषां प्राणिनाम् इति न केवलं मनुष्याणाम् अपि तु सर्वेषां प्राणिनाम् आहारः त्रिविधः भवति प्रियः तेषां त्रिविधः भवति प्रियः प्रियः इत्युक्ते इष्टः भवति एवमेव यज्ञः तपः तथा तथा इति तथा इत्युक्ते तथैव यथा आहारः त्रिविधः भवति तथैव इति यथा आहारः त्रिविधः भवति अस्माकं गुणानाम् अनुसारेण अथवा अस्माकं श्रद्धायाः अनुरूपेण अस्माकं श्रद्धायाः अनुरूपेण आहारः त्रिविधः भवति अस्माकं श्रद्धायाः अनुरूपेण एव यज्ञः अपि त्रिविधः भवति एवमेव अस्माकं श्रद्धायाः अनुसारेण एव तपः अपि त्रिविधं भवति एवमेव दानमपि त्रिविधं भवति इति अत्र अन्वयः यज्ञः तपः तथा दानम् यज्ञः अपि त्रिविधः तपः अपि त्रिविधः एवमेव दानमपि त्रिविधः तेषां भेदम् इमं शृणु इति अत्र आहारः सर्वेषां जनानाम् आहारः इत्युक्ते यदि विस्तृतः अर्थः स्वीक्रियते यदा पूर्वं चतुर्थाध्याये एव कश्चित् श्लोकः वर्तते खलु निराहारस्य देहिनः इति विषया विनिवर्तन्ते निराहारस्य देहिनः निराहारः इत्युक्ते यः आहारं न स्वीकरोति इति आहारम् इत्युक्ते आह्रियते इति आहारः सर्वे इन्द्रियविषयाः अपि तत्र स्वीक्रियन्ते परन्तु अत्र सर्वे इन्द्रियविषयाः शब्दस्पर्शरूपरसगन्धाः इति न केवलम् आहारं यत् भोज्यं वर्तते भोज्यपदार्थमेव अत्र उद्दिष्टः न तु सर्वे इन्द्रियविषयाः अत्र न उद्दिष्टाः अत्र यत् भुज्यते तत् भोजनरूपं किं भोजनरूपः आहारः एव तत्र स्वीकृतः अस्मिन् श्लोके स्वीकृतः इति तत्रापि गुणानाम् अनुसारेण भेदः भवति इति राजस तामस राजस सात्विक राजस तामस इति यत् अन्नं वयं स्वीकुर्मः तत्रापि एवं भेदः भवति त्रिविधः भवति प्रियः अत्र आयुर्वेदशास्त्रमिति वर्तते खलु आयुर्वेदे आयुर्वेदः इति वयं जानीमः आयुर्वेदः अथर्ववेदस्य उपवेदः इति कथ्यते वेदानां उपवेदाः अपि सन्ति इति उदाहरणतया किं सामवेदस्य उपवेदः किं तत्र गान्धर्ववेदः अर्थात् म्यूजिक् इति वदामः खलु गान्धर्ववेदः इति अथर्ववेदस्य उपवेदः आयुर्वेदः इत्यपि एवमेव किं यजुर्वेदस्यापि उपवेदः किमपि वर्तते एवम् आयुर्वेदः आयुः आयुः इत्युक्ते अत्र किं तत्र आयुः इत्युक्ते चिरजीवनमिति चिरं जीवनम् एव आयुः अर्थात् यत् अन्नं भुक्तं चेत् अस्माकम् आयुः वर्धते तत् उत्तमम् आहारमिति आयुः अस्मिन् विद्यते इति आयुर्वेदः आयुः अस्मिन् विद्यते इति आयुर्वेदः इति अत्र आयुर्वेदं किं करोति इत्युक्ते कस्मिन् वस्तुनि कः गुणः वर्तते इति विवेचनं करोति आयुर्वेदशास्त्रम् आयुर्वेदशास्त्रे एवं विवेचनं भवति कस्मिन् वस्तुनि अथवा कस्मिन् पदार्थे अथवा कस्मिन् भोज्यवस्तुनि कः गुणः वर्तते अयं किम् इदं वस्तु किं सात्विकम् अस्ति इदं वस्तु राजसं वर्तते इत्येवम् आयुर्वेदशास्त्रे विवेचनं भवति शरीरस्य वर्धनार्थं च बुद्धेः वर्धनार्थं च एवं भवति एवम् आहारः त्रिविधः भवति एवमेव अनेन प्रकारेण एव यज्ञः अपि त्रिधा भवति तेषां भेदम् इमं शृणु इति श्रीकृष्णः वदति अग्रिमकक्षायाम् आयुः अन्नविषये वयम् अग्रिमकक्षायां शृणुमः आहारविषये आहारविषये तदनन्तरं तपः विषये तदनन्तरं यज्ञविषये तदनन्तरं दानविषये इत्येवं त्रयः श्लोकाः एकत्र कृत्वा वयं पठिष्यामः एतावत्पर्यन्तं कश्चित् संशयः वर्तते वा धन्यवादः आचार्य
सन्देहः नास्ति आचार्य। इदानीं तर्हि विरमामः। हरिः ओम् तत्सत्।